हरि ओम साई राम। नाउ वी स्टार्ट। वन सेकेंड ब्रदर। I bow at thy divine lotus feet of our Bhagwan, our God and our Guru, Sri Sanjay Sai Baba. We offer Rudrashtabhishekam at thy divine lotus feet, Bhagwan Baba. Happy birthday, Bhagwan Baba. Charan Sparsh, Bhagwan Baba. Tvam Sharanam Mama. ॐ गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। शुक्लां भरद्रं विष्णुं ध्वजवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते। अगजानन पद्मार्कं गजाननं महर्निशं मनेकदन्तं भक्तानां एकदन्तमुपास्महे। ओम महागणाधिपतये नमः। ओम अपवित्रो पवित्रो सर्ववस्त्रपतो पिबा यस्मदे पुण्डरीकाक्षं बाह्य बाह्य अंतरशुचिः। ओम केशवाय स्वाहा। ओम नारायणाय स्वाहा। ओम माधवाय स्वाहा। ओम गोविंद विष्णु मधुसूदनाथ विक्रमावामना श्रीधरा ऋषिकेश पद्मनाभ दामोदर संकृष्ण वासुदेव पद्युम्ना निरुद्ध पुरुषोत्तम अधोक्षुज नारसिंह अच्युत जनार्दन उपेन्द्र हरे श्रीकृष्ण नम श्रीराम राम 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 उत्तिष्ठन्त भूत पिशाचे भूतिभां भूरिभां का एते शेमग्रोधेन ब्रह्म कर्म समारभे। ओम भूः प्राणायाम। ओम भूः ओम अपो ज्योतिरसोमृतं ब्रह्म भवोर्भुवस्वरो। ओम संकल्पम टेक सम वाटर एंड अक्षता इन योर हैंड एंड होल्ड इट ऑन दिस। मम उपाता दुर्दक्षे द्वारा श्री परमेश्वर प्रीतिध्यम शुभे शोभन मुहूर्ते महाविष्णुराजाज्ञा प्रवर्तमानस्य आद्य ब्रह्मणः द्वितीय परार्थे श्रीपर्वतागल्पे वैवस्वतनमन्तरे कलियुगे प्रथमे पादे भरतवर्षे भरतखण्डे
मेरो दक्षिण दिग्भागे श्रीशैल ईशान्य दिग्भागे प्रमद देशे वसति गृहे अस्मिन् वस्तम वर्तमान शान्द्रमानेन श्री सार्वरिनाम संवत्सरे उत्तरायणे हेमंत ऋतु पुष्यमासे कृष्णपक्षे विद्यादिधौ स्थिरवासरे मखा नक्षत्रे शुभयोगे शुभकरणे एवं गुण विशेषण विशिष्टायां शुभतितौ श्रीमान् अतुलस्य गोत्रः उमामहेश्वरचर्पायोर्ने भगवान श्री संजय साई बाबा नामधेयस अविता नक्षत्रे कुशाल वंश शिव गोत्र जन्मदिन जन्मदिन अध्यम श्री परमेश्वर प्रीत्यध्यम मम श्री एकवार रुद्राभिषेक तदंगत्वेन शिव स्तोत्र शतनामावली पूजा करिष्ये. लीव द वाटर. नाउ वी शैल बी फर्स्ट थिंकिंग ऑफ एज आई सेड वी शैल बी चैंटिंग डिस्क्राइबिंग लॉर्ड शिव एंड देन इनवोकिंग हिम इन अवर बॉडी. ओम अधात्मानगुं शिवात्मकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिक संकासं त्रिनेत्रं पंचवक्तकं गंगाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशांकाकं नागरिग्नोपवीतनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डलचसूत्राणां धारणं शूलपाणिनां ज्वलन्तां पिङ्गलजटाशिखामुद्योतधारणं वृषस्कन्धसमारूढां उमादेहार्धधारणं अमृतेनामृतं शान्तं दिव्यभोगसमन्वितं दिग्देवता समायुक्तं सुरासुर नमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानां रुद्रं वै विश्वरूपिणम् एवं भात्वा द्विजस्य मुखे ततो यजमानारभेत् प्रजानने ब्रह्मं तिष्ठतो पादयो विष्णुर्तिष्ठतो हस्तयो हरत्तिष्ठतो बाह्यो इन्द्रतिष्ठतो जठरे अग्नितिष्ठतो हृदये शिवस्तिष्ठतो कंठे वसवस्तिष्ठतो भक्ते सरस्वती तिष्ठतो नासिको वायुर्तिष्ठतो नयनयोश्चैन्द्रादित्यौ तिष्ठेताम् कर्णयौ अश्विनौ तिष्ठेताम् ललाटे रुद्रं तिष्ठतो मोध्वा आदित्यं तिष्ठतो शिरसिंहादेव तिष्ठतो शिखायै वामदेव तिष्ठतो वृषे पिनाकिनी तिष्ठतो पुरतः शूली तिष्ठतो पार्श्वौ शिवशङ्करौ तिष्ठेताम् सर्वतो वायु तिष्ठतो ततो बहिर्सर्वतो अग्निज्वालमाला परिवर्तिष्ठन्तो सर्वे संगेषु सर्वा देवता यथास्थानं तिष्ठन्तो मां रक्षन्तु यजमानं रक्षन्तु सर्वे सज्जनां रक्षन्तु. Now what we do is, now as I chant, we are just putting the Shivalingam in our Atma. Just put your hand on the Shivalinga, and when I say that, after that you can put it to your chest. Okay. अग्निर्मे वाचि श्रुतः वाग्हृदये हृदयं मयि अहममुदे अमुकं ब्रह्मणि वायुर्मे प्राणे श्रुतः प्राणकं हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि सूर्यो मे चक्षुषिश्रुता चक्षुर्हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि चंद्रमा मे मनसिश्रिता मनो हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि दिशो मे श्रोतये श्रुतः श्रोतकं हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि आपो मे रेतसिश्रिता रेतो हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि पृथ्वी मे शरीरे श्रिताः शरीरकं हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि ओषधि वनस्पत लोमानि श्रिताः लोमानि हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि इन्द्रो मे बले श्रुतः बलगं हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रुतः मूर्धा हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रुतः मन्यहृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि आत्मा महात्मनि स्थिताः आत्मा हृदये हृदयं मयि अहममुदे अमृतं ब्रह्मणि पुनर्महात्मा पुनरायुरागात् पुनः प्राण पुनराकूतमागात् वैश्वानरो रश्मिर्भिर्वावृतानः अन्तःस्पृष्टस्य मृतस्य गोपा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
कुर्वारुकमिव बन्धनान् मुत्योर्मुक्षे यमामृतात् ओम मत्स्य गोपा अश्वस्य रुद्राय विष्णुमहामन्त्रस्य अघोरऋषिः अनुसृष्टः शङ्करगणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य येषो रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादप्रीत्यध्येयपे विनियोगः ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वगत्रात्मने करतरकरपुष्टाभ्यां नमः ओम अग्निहोत्रात्मने हृदय नमः दर्शपूर्णमासात्मने सिरसे स्वाहा चातुर्मास्यात्मने शिखाये वषट् निरूढवस्वन्दात्मने कवचाय हम ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट् सर्वगत्रात्मने अस्त्राय भट ओम भूर्भुवस्वरो मिथिलिग्बन्धः ध्यानम आपातालनभस्तलान्तभुवन ब्रह्माण्डमाविस्फुरत ज्योतिःस्फाटिकलिङ्गमौलिबलसत्पूर्णेन्दुवान्तामुदैः अस्तौकावृकमेकमीशमनिशं रुद्रान्वान्ताजपन्ध्याये धीप्सितसद्दये ध्रुवपदं विप्रो विचिञ्चयेत् शिवम् ब्रह्माण्डव्याप्तदेहावसितैः मरुचा भासमाना भुजङ्कैः कण्ठे कालाः कपर्दा कलङ्कशशिकलाश्चन्द्रकोदण्डहस्ता रक्षा रुद्राक्षमाला प्रकटितविभवा श्याम्भवा मूर्तिभेदा रुद्रा श्रीरुद्रसूक्त प्रकटितविभवान् प्रयश्यन्तु सौख्यम् ॐ गणानां त्वा गणपतिकं हवामहे कविं कमीनामुपवस्त्रमस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्वतानः शृण्वन्नूतिभिः सीदसादनम् ॐ महागणाधिपतये नमः शञ्च मे मयस्य मे प्रियञ्च मेनु कामस्य मे सौमनसस्य मे भद्रञ्च मे शेयस्य मे वस्यस्य मे यशस्य मे भगस्य मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे श्रुतिश्च मे विश्वञ्च मे महत्स मे संविच्च मे जात्रञ्च मे सूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च ममृतञ्च मे अमृतं च मे यक्ष्मञ्च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुदिनं च मे ॐ शान्ति शान्ति शान्तिः. With this we have completed the Lagunyasam. We have invoked Lord in our body. Now we are ready to perform the Rudrabhishekam. Now the Rudra Namakam is starting. But every one Anuvaka, I will stop. Then you can do your Dhupadipa Naivedyam as we said. Yeah, you can start as I chant this mantra, you can start performing the Abhisheka. Om Namaste Rudra Manyava Bhutavatayshave Namaha Namaste Vastu Dhanvane Bahubhyamakate Namaha यातेषु शिवतमा शिवं बभूव देदनुः शिवासरव्या यातवदयानो रुद्रमडयां याते रुद्रशिवा धनोरघोरापकाशिनी तया नस्तन्वासन्तमया गरिजन्ता विजाकशीः यामिषं गरिजन्तहस्ते विपश्यस्तवे शिवां गरिजतां गुरुमाहिकं श्रीपुरुषं जगत् शिवेन वचसा त्वा गिरिजाश्चावधामसि यथा नः सर्वमिज्जगदैक्ष्मकं समनाचत अध्यवोदयद्वक्ता प्रथमो दैवो विषग अहि गर्गश्च सर्वाञ्जम्भयन् सर्वास्ति यातु धान्यः असौजस्ताम्रो अरुण उतमभृस्मङ्गलः ये चेमागुं रुद्राविदो दिक्षुस्तासो वैशागुं हेड हेमहे अचव्यो वसत्पतिनीलग्रीवो विदो इतः उदयनं गोपा अदुसन्नदुसन्दहार्यः उदयनं विश्वभूतानि चतुष्णो मणयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च तन्वनस्तमुभयोराग्नियोज्याम् स्तते हस्तैषवः पराका भगवोप अवदत्यधनुस्वगं सहस्राक्ष शतेषु दे निशीयते शल्याणां मुखा शिवो नः सुमना भव विद्यन्दनः कवर्तिनो विशल्यो बाणवागुम् मुदा अने सन्नस्येष्वाभुरस्य निषङ्गतिः याते हेतुर्मीढुष्टमहस्ते बभूव देदनुः तयास्मां विश्वतस्मयक्ष्मया परिभुजा नमस्ते अश्वायुधायानाकृताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतरस्वान् प्रणक्त विश्वतः अधोय ईशुदिस्तवारे अस्मन्निदेहितम्
Now we have chanted the first one, Dhupam Deepam Naivaidya. भवानी शंकर स्वामिने नमः धूपम आग्रापयामि भवानी शंकर स्वामिने नमः प्रत्यक्ष दीपं संदर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यम् ॐ भवर्भवस्वः रत्सवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं त्वत्तेन प्रशिञ्चाम्यमृतमस्तमृतोऽर्पणमसि श्री भवानी शङ्करस्वामिने नमः नैवेद्यं समर्पयामि ॐ प्राणाय स्वः ॐ अपानाय स्वः ॐ व्यानाय स्वः ॐ उदानाय स्वः ॐ समानाय स्वः ॐ ब्रह्मणे स्वः मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालनं समर्पयामि पादौ प्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि उत्तरापोषणं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि Now we are proceeding for this second one. शंभवे नमः नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरांतकाय त्रिकार्णिकाराय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशान्तिपते नमो नमो वृक्षेभ्यो वरकेशेभ्यः पशूनाम्पते नमो नमो सत्पिञ्जराय श्रीमते मदीनाम्पते नमो नमो ब्लुराय निव्याधिनेन्नानाम्पते नमो नमो हरिकेशायोपवीदिने पुष्पाणाम्पते नमो नमो भवस्य हैत्यै जगदाम्पते नमो नमो रुद्रायादाविने क्षेत्राणाम्पते नमो नमः सूताय हन्त्याय वनानाम्पते नमो नमो रोहिताय स्तपते वृक्षाणाम्पते नमो नमो मर्दने वाल्याय कक्षाणाम्पते नमो नमो भवन्तये वारिवस्कुताय औषधीनाम्पते नमो नमः उच्चैर्घोषाय कन्दयते मृद्धीनाम्पते नमो नमः कृष्णगीताय धावते सत्त्वनाम्पते नमः भवानी शङ्करस्वामिने नमः धूपमाघ्रापयामि प्रत्यक्षदीपं सन्दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यम् ॐ भवर्भुवस्वरदत्सर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं त्वत्तेन प्रशिञ्चाम्यमृतमस्तमृतोऽर्पणमसि श्री भवानी शङ्करस्वामिने नमः नैवेद्यं समर्पयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालनं समर्पयामि पादौ प्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि उत्तरापोषणं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि नमस्सहमानाय निव्याधिनाव्याधिनीनाम्पते नमो नमो ककुभाय निषङ्गिनेस्तेनाम्पते नमो नमो निषङ्गिने शुद्धिमते तत्पराणाम्पते नमो नमो वञ्चते परिवञ्चतेस्तायूनाम्पते नमो नमो निचेरवे परिचरायारण्यानाम्पते नमो नमो सुराविद्योषिकागं सभ्योमुष्कदाम्पते नमो नमो श्रीमद्योनक्तञ्जरभ्यः प्रकृतानाम्पते नमो नमः उष्णीशिनेगिरिचलायपदुञ्जानाम्पते नमो नमो इषमध्यो दन्वानिभ्यश्च भो नमो नम आदन्वानेभ्यः प्रतिदधानेभ्यश्च भो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमो सद्यो विद्वद्भ्यश्च भो नमो नमः आसीनेभ्यश्च यानेभ्यश्च भो नमो नमो सपद्यो जाग्रद्भ्यश्च भो नमो नमो तिष्ठभ्यो दावद्भ्यश्च भो नमो नमः सभाभ्यस्भावदिभ्यश्च भो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च भो नमः भवानी शङ्करस्वामिने नमः नैवेद्य धूपं सन्दर्शयामि भवानी शङ्करस्वामिनः प्रत्यक्षदीपं सन्दर्शयामि
नैवेद्यम ओम भोर्भुः स्वः तत्सवितुर्नारायणं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं त्वत्तेन वचिञ्चामि मत्तं समर्पणमसि श्री भवानी शंकर स्वामिने नः नैवेद्यं समर्पयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालनं समर्पयामि पादौ प्रक्षालनं समर्पयामि मुख प्रक्षालनं समर्पयामि उत्तरकोशं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि नमः व्याधनेभ्यो विविद्यन्तेभ्यश्च वो नमो नमः गुणाभ्यश्रुवं हृदयेभ्यश्च वो नमो नमो गुत्सेभ्य गुत्सपतिभ्यश्च वो नमो नमो वातेभ्यो वातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महत्यक्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यसेनानेभ्यश्च वो नमो नमः चक्षुग्रहसंग्रहेतृभ्यश्च वो नमो नमः दक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमो इषवृद्धो धन्वकुद्भ्यश्च वो नमो नमो मृगयुभ्यस्वभिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः भवानी शङ्करस्वामिने नमः धूपमाघ्रापयामि प्रत्यक्ष दीपं संदर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं ओं भोर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यं त्वत्तेन वचिञ्चामि मत्तमस्तमर्पणमसि श्री भवानी शङ्करस्वामिने नमः नैवेद्यं समर्पयामि ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं ज्ञानाय स्वाहा ओं दानाय स्वाहा ओं समानाय स्वाहा ओं ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तौ प्रक्षालनं समर्पयामि पादौ प्रक्षालनं समर्पयामि मुख प्रक्षालनं समर्पयामि उत्तरापोषं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च स्तिगण्ठाय च नमः कवर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च द्विजिष्ठाय च नमो मेढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजताय च नमः शीघ्रियाय च सेभ्याय च नमो ऊर्म्याय च वस्वन्याय च नमः श्रोतस्याय च दीप्याय च भवानी शङ्करस्वामिने नमः धूपं सन्दर्शयामि प्रत्यक्ष दीपं सन्दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं ओं भोर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं त्वत्तेन वचिञ्चामि अमृतमस्तमर्पणमसि श्री भवानी शंकर स्वामी महा नैवेद्यं समर्पयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि हस्तपक्षां समर्पयामि पादपक्षां समर्पयामि मुखपक्षां समर्पयामि उत्तरपक्षां समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसद्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च सान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुषेताय च आशुरथाय च नमः शूराय च अविन्दते च नमो ब्रह्मणे च वरुधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च भवानी शङ्करस्वामिने महाधूमाग्रापयामि प्रत्यक्षदीपं सन्दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं ओं भोर्भुः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं त्वत्तेन वचिञ्चामि मत्तं समर्पणमसि भवानी शंकर स्वामिने नमः नैवेद्यं समर्पयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा
ओम समाहाय स्वाहा ओम ब्रह्मणय स्वाहा मध्ये मध्ये वाणीं समर्पयामि हस्तौ वृक्षाणां समर्पयामि पादौ वृक्षाणां समर्पयामि मुखवृक्षाणां समर्पयामि उत्तरापोषणं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि नमो दुन्दुभ्याः जाहनन्याय च नमो दुष्णवे च प्रमुजाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमः श्रीक्ष्णेशवे च आयुधने च नमः स्वायुधाय च सुधन्वने च नमः शुद्ध्याय च बध्याय च नमः काड्याय च नीप्याय च नमो सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमः वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च भवानी शङ्करस्वामी नमः धूपं सन्दर्शयामि धूपदीपानन्तरं प्रत्यक्षदीपं सन्दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यम् ॐ भूर्भुवस्वः भवानी शंकर स्वामी नमः नैवेद्यं समर्पयामि ओम प्राणाय स्वाहा ओम बानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणाय स्वाहा मध्ये मध्ये वाणीं समर्पयामि हस्तौ वृक्षाणां समर्पयामि पादौ वृक्षाणां समर्पयामि मुखवृक्षाणां समर्पयामि उत्तरापोषणं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः संघाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः स्ताराय नमः शम्भवे च मयोभवे च नमश्चङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च कूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सकत्याय च प्रवाह्याय च भवानी शङ्करस्वामी महद्रूपमाग्रहमयामि प्रत्यक्षदीपं सन्दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यम् ॐ भूर्भुवस्वः धीमहि धियो यो नः प्रचोदयात् सकल्पं तेन शिञ्चामि अमृतमस्तमतो नमसि श्री भवानी शङ्करस्वामी नमः नैवेद्यं समर्पयामि ॐ प्राणाय स्वाहा ॐ बाणाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा मध्ये मध्ये वाणीं समर्पयामि हस्तौ वृक्षाणां समर्पयामि पादौ वृक्षाणां समर्पयामि मुखवृक्षाणां समर्पयामि उत्तरापोषणं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि Sairam went to do the milk curd and all. No, you should start. That's what I said in the initial. Whatever dravyas you have, you can keep complete doing that. Even if you have not done so far, there's no problem. When we are chanting Chamukam, all the 11 anuvakas, you can do that. Okay, fine. Sorry. Now we are in the 9th anuvaka. Nama irinyaya cha prabhadyaya cha namah kikam shidaya cha kyanaya cha namah kavardhinaya cha punastaya cha namo goshchaya cha grahyaya cha namah stalkaya cha kehyaya cha namah काट्याय च कह्वरेष्टाय च नमः हृदयाय च निवेष्टाय च नमः पागं सव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च लप्याय च नमो ऊर्म्याय च वर्षूर्म्याय च नमः पर्णाय च पग्रशज्याय च नमो पगृणमाय चाभिज्ञते च नमः आख्यदे च प्रकृतदे च नमो वक्रकेभ्यो देवानां हृदयेभ्यो नमो वीशीनकेभ्यो नमो वीचिन्वक्तेभ्यो नम आदिरतेभ्यो नम आमे वक्तेभ्यः भवानी शङ्करस्वामिने नमः धूपं सन्दर्शयामि धूपदीपानन्तरं प्रत्यक्षदीपं सन्दर्शयामि धूपदीपानन्तरं आचमनीयं समर्पयामि नैवेद्यम् ॐ भूर्भुवस्वः धीमहि धियो यो नः प्रचोदयात् सत्यं त्वं तेन प्रसिञ्चामि अमृतमस्तमृतोऽर्पणमसि
श्री भवानी शंकर स्वामी ने नमः नैवेद्यं समर्पयामि ओम प्राणाय स्वाहा ओम अभानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये वाणीं समर्पयामि हस्तवृक्षाणां समर्पयामि पादवृक्षाणां समर्पयामि मुखवृक्षाणां समर्पयामि उत्तरापोषणं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि द्रापे अंधसस्पते दरिद्रन्नीलदोहिताम्बुर्याणामेषां पशूनां माभेर्मारोमो येषां किञ्चनाममत याते रुद्रशिवतनो शिव विश्वाह भेषजी शिवारुद्रस्य भेषजी तया नो मुडजीवसे इमागं रुद्राय तवशेकवर्धिने क्षयद्वीराय प्रभामहे मतिं यथा नः समनुषद्यपते चतुष्पते विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृणानो रुद्रो तनोमयस्कृतिक्षैद्वीराय नमसा विधेमते यच्चञ्चयाश्च मनुराय जयपिता तदस्याम तव रुद्र प्रणीतौ मानो महान्तवतमानोर्भगं मानवक्षं तवतमानवक्षितं मानो वधेर्पितरं मोद मातरं प्रियामानस्तनवो रुद्ररीर्षः मानस्तोकेतन एमान आयुषमानो घोषमानो अश्वेजुरीर्षः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेमते आरात्ते घोघ्न उतपूर्यज्ञे च्वैद्वीराय सुम्नमस्मे ते अस्तो रक्षाजनो अच्च देव ब्रूह्यदाचनः शर्म यच्छद्दिपरः सुतीसुतङ्गत्तसदं युवानं मृगन्न भीममुपहत्नमुग्रम् मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतुर्नग्परिद्वेदस्य दुर्मतिर्घायोः अवस्थिरानगवद्धनुष्टस्त्वमीढ्वस्तोपायतनयाय मृडया मेढोष्टम शिवतम शिवो नः सुमना भवा परमे वृक्ष आयुधं निधाय गतिं वसानाचन विना कम्बिभ्ररागैः विकृतविदो हि धर्मस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्निव पन्तुताः सहस्रान्यसहस्रधा बाहुवोस्तव हेतयः ताशामीशानो भगवः पराचीना मुखाकृते भवानी शंकर स्वामिने नमः धूपमार्पयामि प्रत्यक्ष दीपं संदर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यम् ओम भूर्भुवस्सुः चतुर्वरेण्यं भर्गो देवस्य धीमहि नैवेद्यं समर्पयामि ओम प्राणाय स्वाहा ओम अभानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा धेम धेमानीयं समर्पयामि हस्तवृक्षालनं समर्पयामि पादवृक्षालनं समर्पयामि मुखवृक्षालनं समर्पयामि उत्तरापोषं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि Now we are starting the 11th anuvaka of Namaka. Sahasrani sahasrashoye rudra dibhumyam Deshagum sahasrayavajane vadhanvani dhanmasi Asmin nyahattir navem tarakshe bhava adi Nilagriva jasrikantha sarva adhakshimajara Nilagriva jasrikantha divakam rudra upashita ये उच्चेश सस्पिंजरा नीलग्रीवा विदोहिता ये भूतानामधिपतयो विशकाशकपर्दिनः ये अन्नेषु विविध्यन्ति मात्रेषु विभुतो जनान ये पदां पदिरक्षय ऐदभृदाय व्युधः ये तीर्थानि प्रचरन्ति शुकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुं सत्सितो रुद्राविदस्थिरे येषागुं सहस्रयोजने वधन्वानि धन्मसि नमो रुद्रेभ्यो य पृथिव्याम्यन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमशवस्तेभ्यो दश प्राचीदश दक्षिणा दश प्रतीचीत चोदीचीत चोद्वास्तेभ्यो नमस्ते नो मृणयन्तु तेयं तिष्णो यश्च नो द्वेष्टितं मोजन्भे ददामि प्रेम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मुक्तोर्मुक्षीयमामृतात्
यो रुद्र वग्नो यो अप्सुय ओषधीषु यो रुद्र विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु तमस्तु शुषुधन्वायो विश्वस्य चैतिपेशजस्य विश्वामहेशो मनसाय रुद्रं नमो वरदेवमसुरं दिवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेशयो यगुं शिवाभिमर्षिणः ए दशा श्रमयितं पाशामुख्यो मध्याय हन्तवे तान्यज्ञस्य मायया नो सर्वान् वैजामहे मुद्यवेश्वः ओम नमो भगवते रुद्राय विष्णवे मृत्युं ने पाहि प्राणानान्यन्ते रुद्रो महाविशान्तकः येनान्येनाप्यायस्व सदाशिवो ओम शांति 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 श्री भवानी शंकर स्वामिने नमः भूपमाग्रहयामि प्रत्यक्ष दीपं संदर्शयामि धूपदीपानन्तरं शुद्धा चमनीयं समर्पयामि नैवेद्यं ओं भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यन्वर्तये नमः शञ्चामि अमृतमस्तमृतोऽर्पणमस्तु श्री भवानी शङ्करस्वामिने नमः नैवेद्यं समर्पयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा मध्ये मध्ये अपानीयं समर्पयामि हस्तप्रक्षालनं समर्पयामि पादौ प्रक्षालनं समर्पयामि मुख प्रक्षालनं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि Is everyone done? With this, now we have completed chanting of Rudra Namakam, that is prostrating of the Lord Shiva. With every Anuvaka, we have offered our prasadam. Now the 11th Anuvaka is finished. We are going to start now Chamakam. Chamakam means all our desires that we have, whatever the desires that we have. Here in the list, we have 360 desires, which we are asking Lord Rudra. But in the last Anuvaka, besides all this, the human desires are so countless, are limitless, you know. We always ask him, besides whatever that I asked you in all the 10 Anuvakas above, I still, if at all I missed out anything, please give me that also. So this is what we are asking for, because Lord Shiva is Bola Shankara. So the moment you prize him, he offers you everything. Now what we do is, we start the Chamaka chanting, and all of you please keep whatever dravyas you have. With this Abhisheka, we can finish all the dravyas that whatever you have. Okay, I shall keep chanting on. There will not be any Dhupati Paravedyam now in this. We will straight go up to 11 Anuvakas with only Abhisheka. Agna Vishnu Sajosa Shema Vardhantu Vayangiraha Jumnayarbhaje Viragatam वाजस्य मे वसवस्य मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे शोकस्य मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे जुश्च मे चित्तं च माधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मवोजश्च मे सहश्च मायुश्च मे जरा च आत्मा च मे धनुश्च मे शर्म च मे वर्म च मे अंगानि च मे स्थानि च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुपदं सुखं च मे सुपदं च मबुद्धिं च मे क्लुप्तश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियं च मे नु कामश्च मे कामश्च मे शौमनसस्य मे भद्रं च मे श्रेयश्च मे वश्यस्य मे यशस्य मे भगस्य मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमस्य मे धृतिश्च मे विश्वं च मे महत्स मे संविच्च मे चाक्रं च मे सूश्च मे विसूश्च मे क्षीरं च मे लयश्च ममृतं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुदिनं च मे ऊर्च मे सूनृता च मे पयश्च मे रसस्य मे घृतं च मे
प्रियंगवस्य मे नमस्य मे श्यामकाश्च मे निवाराश्च मे अस्माच मे मृत्तिकाच मे गृहस्य मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशं च मे तपश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपयश्च मे विरुधयश्च मे ओषधयश्च मे कृष्णपच्यं च मे कृष्णपच्यं च मे ग्राम्याश्च पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिं च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च महेन्द्रश्च मे सोमश्च महेन्द्रश्च मे सविता च महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे पूषा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रस्य महेन्द्रश्च मे वरुणस्य महेन्द्रश्च मे तस्वा च महेन्द्रश्च मे धाता च महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे श्विनौ च महेन्द्रश्च मे मरुदत्त महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथ्वी च महेन्द्रश्च मे अन्तरिक्षं च महेन्द्रश्च मे दौ च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे मूर्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे अगंशश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च मे उपांशश्च मेन्दर्यामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च म आग्रगणयश्च मे वैश्वदेवस्य मे ध्रुवस्य मे वैश्वानरश्च मे ऋतुग्रहाश्च मे त्रिगाह्याश्च मे ऐन्द्राग्नश्च मे वैश्वदेवस्य मे मरुत्पतीयाश्च मे महेन्द्रश्च मे आदित्यस्य मे सावित्रस्य मे सारस्वतश्च मे पौष्णश्च मे पार्थिवदश्च मे हार्योजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णीयाश्च मे शुचश्च मे चमाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे दिशवने च मे द्रोणकरस्य मे वायव्यानि च मे भूतमृच्छवनीयं च मे आधवनीयं च मे आग्नेद्रं च मे हविर्दानं च मे ग्रहस्य मे सदस्य मे पुरोडाशाश्च मे वचताश्च मे बृहस्य मे स्वगाकारश्च मे अग्निश्च मे धर्मस्य मे अर्कस्य मे सूर्यस्य मे प्राणस्य मे स्वगेहस्य मे पृथ्वी च मे दितिश्च मे दितिश्च मे दौ च सक्वरी रङ्गलयो दिशस्य मे यज्ञेन कल्पेता मुच्च मे सामस्त मे स्तोम च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतश्च मे व्रतं च मे होरात्रयो वृष्टा बृहत् दन्तरे च मे यज्ञेन कल्पेता गर्भात्स मे वत्सात्स मे त्रविश्च मे त्रवीच मे दित्यवाच मे दित्यवही च मे पञ्चाविच्च मे पञ्चावीच मे त्रिवत्साच मे त्रिवत्साच मे तुर्यवाच मे तुर्यवही च मे पष्टवाच मे पष्टवही च मे उक्षाच मे वशाच मे ऋषभश्च मे वेहश्च मे ध्वाच मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां द 11th अनुवाक ऑफ चमकम This is we are saying. Ekachame. What I am saying is all the even numbers and odd numbers, whatever that ends with that, all numbers, whichever I forgot, please provide me that. That is what we are now asking Rudra. Ekachame, trishashame, panchachame, saptachame, navachame, ekadashachame, trayodashachame, panchadashachame, saptadashachame, navadashachame. एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे चतुस्सष्ट मेष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षत्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्च पिजश्च क्रतुश्च शुवश्च मूर्धा च वस्नेश्चाञ्चायनश्चाञ्चस्य भवनश्च भवनश्चाधिपतिश्च
ओम इडादे होर्मनो यज्ञने बृहस्पतिरत्कामदानिशिशकं दिशद्विश्वे देवासूक्तवा चपृथिवी मातर्मा माहिगंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवतिश्चानि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देव अवत्तु शोभायै पितरोऽनुमदन्तु ओम शांति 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 ईश्वरा सो विद दिस द चैंटिंग ऑफ रुद्र रंकम एंड रुद्र चमकम इज ओवर नाउ आई शैल बी चैंटिंग ऑन पुरुष सूक्तम श्री सूक्तम एंड नारायण उपनिषद इन द मीन टाइम व्हाइल आई एम चैंटिंग प्लीज डू ऑल योर क्लीन अप एंड डू वंडरफुल अलंकारम एंड कीप लॉर्ड रुद्र रेडी फॉर Archana is 108 namas which I am chanting, which you will be doing, offering the flowers on the Archana. Om tacham yora mudi mahe gatum ignaya gatum ignapataye daivi swastirastunah swastir manushebhyah urvam jagat bhejajam sannostu divade sanjatushpade om shanti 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 ओम सहस्र शीर्ष पुरुष सहस्राक्ष सहस्रपाद सभुविं विश्वतो वृत्वा अद्यदिष्टदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यद्भव्यं उदां तत्त्वस्येषानः यदन्नेनाधिरोहति एतावानस्य महिमा अतो जायागस्य पुरुषः पादस्यः विश्वभूतानि त्रिपादस्यामृतं दिवि ततो पश्चाद्भूमिमथोपुरेण हविष देवायज्ञमतन्वता वसन्तो अस्य सीदाज्यं ग्रीष्म शरद्दभिः सप्तासासं परिदयः ृषदाजं पशुगुश्चाग्रे वायव्याने आरण्यां ग्राम्याश्चे तस्माद्यज्ञात्स्वर्रहुतः कतिधान्यकल्पयन् मुखं किमस्य कौ बाहो कौरु बाधो उच्येत ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्चः पद्यागं शूद्रो अजायत चंद्रमा मनसो जातः चक्षो सूर्यो अजायत मुखान्दिन्दश्चाग्निश्च प्राणाद्वारजायत नाभ्या आसीदन्तरिक्षं श्रीष्णो दौत्समवर्तत पद्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं वृषं महान्तम् आदित्यवर्णं तमुदस्तु पारयत् सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वान् भिवदन् निदास्ते सकल्प विद्वान् पतिः सहस्रः समेवं विद्वान् अमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमजयन्त देवाः तानि सर्वाणि प्रथमान्यासन् देहनाकं महिमानस्य चन्ते यत्र पूर्वे साध्याः सन्ति देवा ॐ नमो नारायणाय अद्य सम्भूतः पृथिवैरसास्य विश्वकर्मण समवर्ततादि तस्य तष्ट्वाभिध्रुवमेधे तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमुदस्तु परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनाय अजावतिस्तरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा व्रजा नयं धियोनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋच ब्राह्मं जनयन्तः
देवा अग्रे तदब्रुवन् यस्तैव्यं ब्राह्मणो विद्या तस्य देवा असन्वसे हेश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अवं मनिषाणा सर्वं मनिषाणा ॐ शान्ति शान्ति शान्तिः नौ श्री सूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तान् महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्तिनाथ प्रबोधिनीं श्रियं देवीमुपां मये श्रीयन्मादेवीजुङ्गां कांसोऽस्मितां हिरण्यप्राकारमात्रां जलन्तीं तृप्तां तर्पयन्तीं पत्ने स्थितां पद्मवर्णां तां यो महत्पये श्रियं चन्द्रां प्रभासां यशसां जलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मयि नश्यतां मृणे आदित्यवर्णे तमसोऽधिजातो वनस्पतिश्च वक्षोद बिल्वः तस्य फलानि तपसानुदन्तमायान्तराश्च बाह्या अलक्ष्मिः उपैतमां देवसखा कीर्तिश्च मणिना सह पादुर्भूतोऽस्मरा स्वेष्मिन् कीर्तिमुद्धिं ददातु मे चुक्तिपाशामलान् ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसंवृद्धिं चां सर्वां निर्गुणमे गृहेत् गन्धद्वारां द्रादृश्यां नित्यपुष्टां करीषिणीम् ईश्वरीयं सर्वभूतानां तां यो महत्पये श्रियं मनसः काममापूतिं वाचः सत्यमसीमहे पशूनां रूपमन्यस्य मयि श्रीश्रयताम्यशः कर्धमेन प्रजा भूता मयि सम्भव कर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रिदन्तु सिग्नानि चिक्री तव समे गृहे न च देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह आर्द्रां न्यःकरणीं यस्मिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह तान् आवह जातवेदो लक्ष्मीमनपकामिनीं यस्यां हिरण्यं प्रभूतं गासो गावो दासो स्वान्विन्देयं पुरुषानहम् यस्य च प्रेतो भूत्वा जुहयाद्वाजमन्वहं श्रियः पञ्चदश सन्त श्रीकामः सततं जपेत् पद्मासने पद्मौरु पद्माक्षी पद्मसम्भवे मां भवस्य पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषदां देवी सर्वकामाञ्च देहि मे पुत्रपौत्रधनं धान्यं हस्य स्यादिकवेदतम् प्रजानां भवति माता आयुष्मन्तं करोतु मां धनमग्ने धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पति वरुणं धनमश्नुते वैनते सोमं पिबः सोमं पिबतु वृद्धः सोमं धनस्य शोभिनो मह्यं ददातु शोभिनः न क्रोधो न तमात् सर्यं न लोभो नाशुभामतिः भवन् जगतपुण्यानां भक्तानां श्रीशोक्तञ्जपेच्छदा पर्षन्तते विभावरी दिवो अभृश्य विद्युतः रोहन्त सर्वबीजान्यव ब्रह्मद्विषोजुः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मतलायदाक्षि विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधत्वा व्यासा पद्मासनस्था विपुलतटिकटी पद्मपत्रायदाक्षि गम्भीरावृत्तनाभिस्तनभरतनमितसुप्तवस्तोत्तरीया लक्ष्मी दिव्यै गजेन्द्रै मणिगणखचितै स्नाविदाहै मकुम्भै त्यं च पद्महस्ता मम वसति गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दगडाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मीः सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशौपासमभीतिवृत्ताङ्करै वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेहवाद्यां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्यत्र्यम्बके देवी नारायणी नमोऽस्तुते नारायणी नमोऽस्तुते नारायणी नमोऽस्तुते
सरसजनयने सरोजनिलये सरोज सरसजनिलये सरोजहस्ते धवलतरांशुकगन्धाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् वैष्णवत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णोप्रेषकीं देवीं नमामच्युतवल्लभां महादेवे च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवत्सस्य वायुष्यमारोग्यमाविधात् अवमानं महीयते धनं धान्यं वशुं बहुपुत्राहं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्यपापक्षुदपमुत्यवः भयशोकामनस्तावा नश्यन्तु मम सर्वदा श्रिय जातश्रिय अनिर्याय श्रियम्बया जनेतृभ्यो ददातु श्रियं वसाना अमृतमायान् भजन्ति सद्यः सविता विदध्यो श्रिय एवैनं तस्यामाधादि सन्ततं दावशकृत्यं सन्दत्तं सन्दीयते प्रजाया पशुभिः एवं वेदा ॐ महादेवे च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ सन्नो मित्रस्यं वरुणः सन्नो भवत्पर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि ॐ शान्ति शान्ति शान्तिः ॐ सहनावपतु सहनौभुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ मधपुरुषो हवै नारायणो कामायत प्रजा सुजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागंसि नारायणादेव समुत्त्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ मधनिष्ठो नारायणः ब्रह्मा नारायणः शिवस्य नारायणः चक्रस्य नारायणः यावा पृथिवौ च नारायणः कालस्य नारायणः दिशस्य नारायणः ऊर्ध्वस्य नारायणः अधस्य नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदकं सर्वं यद्भूतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यात शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्याग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमिध्येति अनपभ्रुव सर्वमायुरेति विन्दते प्राजापत्यगं रायस्पौषं गौपत्यं ततो मृतत्वमश्नुते ततो मृतत्वमश्नुत इति एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तनेकधा समवर्तते ततोमिति यमुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठ भुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तदिदावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकं नारायणं कारणरूपमकार परब्रह्मोम् एतदधर्वशिरो योधिते प्रातरधीयानो रात्रिकृतं पापं नाशयति सामयधीयानो दिवसकृतं पापं नाशयति माध्यान्दि आदित्याभिपको धियानः पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायणपुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति इत्युपनिषत् ॐ शांति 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 विद दिस वी हैव कंप्लीटेड द चैंटिंग ऑफ पुरुष सूक्तम श्री सूक्तम एंड नारायण उपनिषद बाय नाउ आई गेस ऑल ऑफ यू मस्ट बी रेडी विद अलंकारम नाउ वी विल प्रोसीड विद द
Sahasrachana, that is 108. I shall be reading the mantras one by one. Please offer the flowers and akshatas and other puja dravyas. Om Shivaya Namaha, Om Maheshwaraya Namaha, Om Shivaya Namaha, Om Maheshwaraya Namaha, Om Shambhave Namaha, Om Pinakine Namaha, Om Sashirekhaya Namaha, Om Vamadevaya Namaha, Om Virupakshaya Namaha, Om Kavardhane Namaha, Om Nilalohitaya Namaha, Om Shankaraya Namaha, Om Shulapane Namaha, Om Kaduangire Namaha, Om Vishnuvallabhaya Namaha, Om Sipivishthaya Namaha, Om Ambikanadhaya Namaha, Om Srikanthaya Namaha, Om Bhaktavatsalaya Namaha, Om Dhavaya Namaha, Om Sharvaya Namaha, Om Trilokeshaya Namaha, Om Sitakanthaya Namaha, Om Shivapriyaya Namaha, Om Ugraya Namaha, Om Kaumaraya Namaha, Om Kapaline Namaha, Om Kaumarine Namaha, Om Andhakasurasudhanaya Namaha, Om Gangadharaya Namaha, Om Lalataakshaya Namaha, Om Karakalaya Namaha, Om Kripanidhaye Namaha, Om Bhimaya Namaha, Om Parasvahasthaya Namaha, Om Murugappane Namaha, Om Jadhadharaya Namaha, Om Kailasavasine Namaha, Om Kavachine Namaha, Om Kathoraya Namaha, Om Tripurantakaya Namaha, Om Vrishankaya Namaha, Om Vrishabharudaya Namaha, Om Bhasmadurita Vigrahaya Namaha, Om Samapriyaya Namaha, Om Sarvamayaya Namaha, Om Trayimurtaye Namaha, Om Manishwaraya Namaha, Om Sarvajnaya Namaha, Om Paramatmane Namaha, Om Soma Suryagni Lochanaya Namaha, Om Havishe Namaha, Om Ignamayaya Namaha, Om Somaya Namaha, Om Panchavaktaya Namaha, Om Sadashivaya Namaha, Om Visveshwaraya Namaha, Om Veerabhadraya Namaha, Om Gananadhaya Namaha, Om Prajapataye Namaha, Om Hiranyaretase Namaha, Om Durdashyaya Namaha, Om Girishaya Namaha, Om Girishaya Namaha, Om Nagaya Namaha, Om Bhujangabhushanaya Namaha, Om Bhargaya Namaha, Om Giridhanvane Namaha, Om Giripriyaya Namaha, Om Kritivatase Namaha, Om Purarataya Namaha, Om Bhagavate Namaha, Om Brahmadhadipataye Namaha, Om Mrityunjayaya Namaha, Om Sukshmatanave Namaha, Om Jagadvapine Namaha, Om Jagadguruve Namaha, Om Yomakeshaya Namaha, Om Mahasena Janakaya Namaha, Om Charvikramaya Namaha, Om Rudraya Namaha, Om Bhutapataye Namaha, Om Sthanave Namaha, Om Mahimudyaya Namaha, Om Digambaraya Namaha, Om Ashtamurtaye Namaha, Om Anekatmaya Namaha, Om Swatiktaya Namaha, Om Shuddha Vigrahaya Namaha, Om Shashvataya Namaha, Om Khandavarasave Namaha, Om Ajaya Namaha, Om Pashavimochakaya Namaha, Om Mrudaya Namaha, Om Pashupataye Namaha, Om Devaya Namaha, Om Mahadevaya Namaha, Om Avyayaya Namaha, Om Haraye Namaha, Om Bhushadantamide Namaha, Om Avyaktaya Namaha, Om Dakshadwaraharaya Namaha, Om Haraya Namaha, Om Bhaganetrabide Namaha, Om Avyaktaya Namaha, Om Sahasrakshaya Namaha, Om Sahasravadaya Namaha, Om Apavargapradayine Namaha, Om Anantaya Namaha, Om Tarakaya Namaha, Om Shri Parameshwaraya Namaha, Shri Bhavani Shankara Swamine Namaha, Anavidha Parmana Patra Pushpakshatan Samarpayami. Now we will have Dhubam Deepam Naivedyam. This time this Naivedyam is Maha Naivedyam. అది మంత్ర పుష్పం చెప్పినప్పుడు ధూపం తీసుకో. బలాయ నమః యత్పురుషం యథదో కతిధాన్య కల్పయన్ ముఖం కిమస్య కౌ బాహూ కావూరూ బాధా ఉచ్యతే అవదత్యత స్వగం సహస్రాక్ష సదేశుదే నిషేధ శల్యాణాం ముఖా శుభో నః సుమనా భవ. శ్రీ భవానీ శంకర స్వామినే నమః. ధూపవాగ్రాపయామి. బల ప్రమథనాయ నమః. బ్రాహ్మణ్యోస్య ముఖమాసీత్ బాహూరాజన్యకృతః ఊరూ తదస్య యద్వైశ్చః పద్యాగం శూద్రో అజయత విద్యం దనః కవర్దినో విశల్యో బాణవాగం ముత అనే సన్నశేషవాభృశ్య నిషంగతః. శ్రీ భవానీ శంకర స్వామినే నమః. సాక్షాత్ దీపం సందర్శయామి.
तक्षदीपं संदर्शयामि धूपदीप अनन्तरं शुद्ध आचमनीयं समर्पयामि. All of you, please, I'll just give 1-2 minutes. Please bring all your Mahanaivedyam in place and we now offer the Mahanaivedyam. सर्वभूत दमनाय नमः. चंद्रमा मनसो जातः, चक्षुः सूर्यो अजायत, मुखादिन्दश्चाग्निश्च प्राणाद्वारज द्वायुरजायात. याते हेतुर्मे हृष्टमहस्ते भगवते तनहो तयास्मान् विश्वतस्ममैक्ष्मया परिभुजा. ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. सत्यं तुर्तेन प्रशंसयामि अमृतमस्तु अमृतोऽर्पणमसि. भवानी शङ्करस्वामिने नमः. महानैवेद्यं समर्पयामि. ॐ भूर्भुवस्वतर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. सत्यं तुर्तेन प्रशंसयामि अमृतमस्तोऽर्पणमसि. भवानी शङ्करस्वामिने नमः. महानैवेद्यं समर्पयामि. ॐ प्राणाय स्वः. ॐ आनाय स्वः. ॐ व्यानाय स्वः. ॐ उदानाय स्वः. ॐ समानाय स्वः. ॐ ब्रह्मणे स्वः. मध्ये मध्ये पानीयं समर्पयामि. हस्तौ प्रक्षालनं समर्पयामि. पादौ प्रक्षालनं समर्पयामि. मुखप्रक्षालनं समर्पयामि. उत्तरापोषणं समर्पयामि. मुखे शुद्ध आचमनीयं समर्पयामि. ताम्बूलम् मनोन्मनाय नमः. नाभ्यासीदन्तरिक्षं श्रीष्णोदौचम वर्तत. पद्यागं भूमिद्यशस्तोतात् तथा लोकागं अकल्पयन्. नमस्ते अश्वायुधाय नाथताय विष्णवे. उभाभ्यामुतदे नमो बाहुभ्यां तव धन्वने. श्री भवानी शङ्करस्वामिने नमः. ताम्बूलं समर्पयामि. ताम्बूलानन्तरं शुद्ध आचमनीयं समर्पयामि. Now we do arati. Ma. अघोरेभ्यो दघोरेभ्यो घोर घोर घरेभ्यः सर्वेभ्यो सर्व सर्वेभ्यो नमस्ते अस्तु रुद्र रूपेभ्यः. वेदाहमेदं मृगं महान्तम् आदित्यवर्णं तम दस्तु परे. सर्वाणि रूपाणि चित्तदेह नामानि कृत्वान् नवदन्यदास्ते परते धन्वनो हेतरस्वान् प्राष्टु विश्वतः लोहिर्दृष्टपारे अस्मन्निदेहितम्. नमो भवाय चन्दचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नेत्रैवाय मङ्गलम् कुशारूढाय भीमाय व्याघ्रधर्माम्बराय मधूनां पदे सुन्दरं गौरीकान्ताय मङ्गलम्. भस्मदोलितदेहाय व्यालयिनोपवीतने रुद्राक्षमालभूषाय व्योमकेशाय मङ्गलम्. सूर्यचन्द्राङ्गनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय समदेशाय मङ्गलम्. मृत्युञ्जयाय साम्बाय दृष्टिचन्द्रकारणे त्र्यम्बकाय हांसाय च लोकेशाय मङ्गलम्. गङ्गाधराय सोमाय मनोहरे आत्मने रुद्राय प्राग्नाय वामदेवाय मङ्गलम्. सज्जोजाराय सर्वाय भव्यज्ञानप्रदाय ईशाय नमस्तुभ्यं पञ्चवृत्ताय मङ्गलम्. सदाशिवस्वरूपाय नम तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम्. श्री भवानी शङ्करस्वामिने नमः. आनन्दकर्पूरनीराजनं सन्दर्शयामि.
Namaskar Omi. Please take to yourself. Now, Sairam teacher, we have time for the Mantra Pushpam or should I take a Lagu Mantra Pushpam? We'll chant Mantra Pushpam, then afterwards. Yes, okay. If possible, please everyone stand up with some flowers and Akshita on your hand, please. Now we chant Mantra Pushpam. योपां पुष्पं वेदा पुष्पवान् पजावान् पुष्मान् भवति चंद्रमा वा अपां पुष्पं पुष्पवान् पजावान् पुष्मान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति अग्निर्वा अपामायतनं आयतनवान् भवति याग्नेरायतनं वेदा आयतनवान् भवति आपो वा अग्नेरायतनं आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति वायुर्वा अपमायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति असौ वै तपं नपामायतनम् आयतनवान् भवति योमश्यतवत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतवत आयतनम् आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति चन्द्रपावाम् अपमायतनम् आयतनवान् भवति यः चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपमायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपमायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपमायतनं वेद आयतनवान् भवति पर्जन्यो वा अपमायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति संवत्सरो वा अपमायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद याप्सुनावं प्रतिष्ठितां वेद प्रत्येवतिष्ठति किं तद्विष्णोर्बलमाहुः कादीप्ति किं परायणम् एको यद्धारयद्देवः रेजति रोदसी मुभे वादादिष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् राजादिराजाय प्रसय्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु वीराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायोः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोन्नमः अन्तस्तर्थभूतेशुभायां विश्वमोतिषु अम्यग्नस्वं मदत्तारस्वम् इन्द्रस्वगं रुद्रस्वं विष्णुस्वं ब्रह्मस्वं प्रजापतेः तं तदाप आपो ज्योतिरसोमृतं ब्रह्मवो भुवसुरो ईशानसर्वविद्यानामेश्वरसुरभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपति ब्रह्मा शुभो मे अस्तु सदाशिवोम् ओम् नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः भवानी शङ्करस्वामिने नमः सुवर्ण दिव्य मंत्र पुष्पम समर्पयामि
Atma Pradakshinam, just three times, please do your circumps. Or you can do sit by yourself, you can do Atma Pradakshinam. You don't have to do physically, possible, you can do it. तानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मां पापसम्भवां त्राहि मां कृपया देव शरणागतवत्सल अन्यथां शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर छत्र चामर गीत नृत्य आन्दोलिका अश्वारोहण गिरारोहण समस्त समस्त राजोपचार शक्तोपचार दैवोपचार भक्तोपचारान् मनसा समर्पयामि यस्य स्मृत्याक्ष नामोक्त तपः पूजा क्रियादिषु नून्यं सम्पूर्णतां याति सद्यो वन्देतमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर यत्पूजितं मया देवा परिपूर्णं तदस्तुते अनया यथाशक्ति पूजाय भगवान् सर्वात्मक श्री भवानी शंकर स्वामी सुप्रसन्नो सुप्रीतो वरदो भवतो एतत् फलं श्री परमेश्वरार्पणमस्तु समस्त व्याधि निवारणम् समस्त पाप क्षयकरम् श्री भवानी शंकर स्वामी नमः पाद उदकम पावनम शुभम यू कैन गिव योर चिल्ड्रन एंड एवरीबॉडी ऑल फैमिली प्लीज हैव द तीर्थम अकाल मृत्यु हरणम सर्व व्याधि निवारणम समस्त पाप क्षयकरम श्री भवानी शंकर स्वामी नमः पाद उदकम पावनम शुभम साइरम टीचर असतो मा सगमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतम् गमय शांति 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 सर्वेषां स्वस्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां पूर्णं भवतु सर्वेषां मङ्गलं भवतु ॐ शान्ति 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 नाउ वी विल बी ऑफरिंग भगवान श्री संजय साई आरती
Chitra, we can't hear you. We still can't hear you, Chitra. Is it muted? At many places we can't hear you, Chitrama, we can't hear you. No, it is, I have unmuted. Can you hear me, Mayra? Yeah, we can hear you now, Chitra. Okay. We can hear you now. Dear Bhagwan, happy birthday to you. Getting chance to tell so many times. Happy birthday to you, dear Bhagwan. We are really happy and grateful for all your blessings to perform this Rudrabhishekam in different parts of the world. Swami, only your grace and your love and blessings has helped us to offer Rudrabhishekam at your lotus feet. We all are blessed, Swami, with your immense grace. I also pray for our special priest, Brother Uma Mageshwaran, who has beautifully guided all of us in this Rudrabhishekam journey. Swami, we love you so much. I don't know to say anything more than that. We offer ourselves, take care of everybody, and may the whole world be suffused with love, good health, and peace. Tvameva charanam mama sai deva. Kayena vacha manaseendriyairva buddhyatmana va prakrute svabhava karomi yasya sagalam parasmai narayanayeti samarpayami Saishwarayeti samarpayami Sanjay Saishwarayeti samarpayami Om Shanti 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 समस्त जीवा सुखिनो भवन्तु समस्त जीवा सुखिनो भवन्तु समस्त जीवा सुखिनो भवन्तु ओम शांति शांति Jai Bolo Bhagwan Shri Sanjay Sai Baba Ji Ki Jai Jai Bhagwan Shri Sanjay Sai Baba Ji Ki Jai Jai Bolo Bhagwan Sai Shiva Trambakeshwara Pashupati Nath Bhagwan Shri Sanjay Sai Baba Ji Ki Jai Jai Sai Ram Happy birthday Swami Sai Ram, happy birthday, Swami. Happy birthday, Sai Ram. Happy birthday, Swami.
Happy birthday, Swami Sai Ram. Sai Ram, Sai Ram. Happy birthday, Swami Sai Ram. Happy birthday. Happy birthday, Sai Ram. Jai Sai Ram. Jai Sai Ram. Jai Sai Ram. Happy birthday, Bhagwan Baba. Happy birthday, Mama. Swami. Everyone has finished wishing Swami. Happy birthday, Swami. Happy birthday, Swami. Sam Saranam Bhagwan Baba.